ॐ नमो भगवते दत्तात्रेयाय अवधूताय दिगम्बराय विधिहरिहराय आदितत्त्वाय आदिशक्तये त्वं चराचरात्मकः सर्वव्यापी सर्वसाक्षित्वं दिक्कालतीतः त्वं द्वन्द्वातीतः विश्वात्मकः त्वं विश्वदारः विश्वेशः विश्वनादः त्वं, त्वं विश्वनाटकसूत्रधारः त्वमेव केवलं कर्तासि त्वम् अकर्तासि च नित्यं त्वम् आनन्दमयः ध्यानगम्यः त्वम् आत्मानन्दः त्वं, त्वं, त्वं परमानन्दः त्वं सच्चिदानन्दः त्वमेव चैतन्यः चैतन्यदत्तात्रेयः ॐ चैतन्यदत्तात्रेयाय नमः त्वं भक्तवत्सलः भक्ततारकः भक्तरक्षकः दयागनः भजनप्रियः त्वं पतितपावनः करुणाकरः भावभयहरः त्वं भक्तकारणसम्भूतः अत्रिसुतः अनसूयात्मजः त्वं श्रीपादवल्लभः त्वं गाण्डाग्रामनिवासी श्रीमन् नृसिंहसरस्वती त्वं श्रीनृसिंहबानः अक्कलकोटनिवासी श्रीस्वामिसमर्दः त्वम् करवीरनिवासी परमसद्गुरु श्रीकृष्णसरस्वती त्वं श्रीसद्गुरुमाधवसरस्वती त्वं स्मतृगामि श्रीगुरुदत्तः शरणागतोऽस्मि त्वं दीने आर्ते मयि दयां कुरु तव एकमात्रा दृष्टिक्षेपः दुरितक्षयकारकः हे भगवान् वरददत्तात्रेय मामुद्धर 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 इति प्रार्थयामि ॐ द्रां दत्तात्रेयाय नमः ॐ दिगम्बराय विद्महे अवधूताय धीमहि तन्नो दत्तः प्रचोदयात् इति श्री दत्त अथर्वशीर्षं सम्पूर्णम्